लक्ष्मीनारायणस्य ओम नमो मंगलकरण्यादमुख्यकरीणाम् अरुन्धति लोभामुक्तोपजानकी एकत्रोगणत्वामित्रेणस्वति दमयन्त्यादिमहामदेवतानाम् हरिचन्द्रनलकर्तमलोत्सकर्तव्यात्क्रीणाम् रामहितोदयान्यम्बरमणोग्र देवययादिनभुजदेवेन्द्रमहाराजानाम् मेरुवन्दरत्रगणाम् कुलपर्वतानां नवग्रहाणां दशावताराणां एकादशपुराणां द्वादशादित्यानां त्रयोदशादित्यानां विशेषां चतुर्दशं महारणानां पञ्चादशभूषणीनां षोडशमानाम् अश्विन्यादितन्त्राणां प्रजापतिर्वैराणां काम्यनार्गारङ्गहङ्कार वैशेषिकव्याख्यप्रगाग्रह वैडूर्यादि नवशास्त्राणां दधिगुणरञ्जनां सर्वग्रह सुप्रीताः सुप्रसन्नावरदा भवतु नमः पार्वतीपतये हर हर अदण्ड हर हर नमः गोवाय रुद्राय नमः चान्द्राय नमः शङ्काय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हन्त्यसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च पार्वती परमेश्वर स्वामिनः नानाविध विचित्र परिमळ पत्र पुष्पहारान् समर्पयामि स्वामिनः